ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಸೂರ್ಯದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಶಿವದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು 48 ದಿನಗಳ ಕಾಲ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಜಾತಕದಲ್ಲಿರುವ ಎಲ್ಲ ದೋಷಗಳು ನಾಶವಾಗುತ್ತವೆ, ಸಂಕಟಗಳು ದೂರವಾಗುತ್ತವೆ, ಪಾಪಗಳು ನಾಶವಾಗಿ ಪುಣ್ಯವೃದ್ಧಿಯಾಗುತ್ತದೆ, ಸತ್ಕರ್ಮ ಮಾಡುವ ಸದ್ಬುದ್ಧಿ ಬರುತ್ತದೆ ಮತ್ತು ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಅಡಿಗೆ ಮಾಡುತ್ತಿದ್ದಾಗ ಬೆಂಕಿ ತಾಗಿ ಉರಿಯಾಗುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಸ್ವಲ್ಪ ಲೋಳೆ ಸರದ ರಸಕ್ಕೆ ಸ್ವಲ್ಪ ಬೆಣ್ಣೆ ಹಾಗೂ ರೋಸ್ ವಾಟರನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಇದನ್ನು ಉರಿಯುತ್ತಿರುವ ಜಾಗಕ್ಕೆ ಹಚ್ಚಿ. ತುಂಬ ಉರಿಯುತ್ತಿದ್ದರೆ ಮತ್ತು ಆ ಜಾಗದಲ್ಲಿ ಆಳವಾಗಿ ಗಾಯವಾಗಿದ್ದರೆ ತಕ್ಷಣ ವೈದ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಕಾಲಾತ್ಮಾ ಸರ್ವಭೂತಾತ್ಮಾ ವೇದಾತ್ಮಾ ವಿಶ್ವತೋಮುಖಃ ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ. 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 कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। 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 कालात्मा सर्वभूतात्मा। वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। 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 एकचक्ररथो यस्य दिव्यः कनकभूषितः।